ఇస్తారా ఓం ఓం నమః శివాయ నమః శివాయ సిద్ధం నమః ఓం శివాయ శివాయ సిద్ధం సిద్ధం నమః నమః చూడు ఒకసారి చూడు ప్లేట్ పట్టుకో చూడు చూడు కాదు అక్కడ హోమం అయిన తర్వాత ఇక్కడ లోపల 10 నిమిషాలు मंगलारती प्लेट తీసుకొచ్చేసి सूक्ष्मवाणी निधाय अग्निस्थापनमहं करिष्ये अग्निस्थापनमहं करिष्येत् ॐ अग्निन्दोतं वृणीमहे भूतारं विश्ववेदसम् अस्य यज्ञस्य कृतः ॐ भूर्भुवस्वः इत्यग्निं प्रतिष्ठाप्य आग्नेये अग्निमावाहयामि स्थापयामि पूजयामि ओम चत्वार शृंगात्रयोस्य पादाग्निर्शीर्षे सप्तः स्याद्वस्य त्रितावद्धो ऋषभो रोदवे देवत्यागुम् आविवेशाः सप्ताः चतुष्शृङ्गो सप्तजिह्वोषेशिका त्रिपात् प्रसन्नभद्रं सुखासीनं रम्भितरं बाणं जटवद्भङ्गोरवर्ममहोद्भजं मेषध्वजं लोहिताक्षं सुप्ताग्निः सप्तजिह्वाय नमः वैश्वानराय नमः अग्नये जातवेदसे नमो नमः नमस्कारान् करोमि अदितेर्ममग्रस्ताः द्वे त्रीणि चत्वारि वायव्यकोणमारभ्याग्नेयन्तं सोमाय स्वाहा सोमाय तन्नमः पुनरेकं द्वे त्रीणि चत्वारि दक्षिणपूर्वार्ते सोमाय स्वाहा सोमाय तन्नमः पुनरेकं द्वे त्रीणि चत्वारि एकं पुनरेकं द्वे त्रीणि चत्वारि एकं द्वे त्रीणि चत्वारि मध्ये अग्नये स्वाहा अग्नय इधं नमः
अदिते नमग्रस्ता हनुमते नमग्रस्ता सरस्वते नमग्रस्ता देवसवितप्रासावे तदादौ ब्रह्मणे नमः ब्रह्मादेवानां पदवी कवीनां शर्विप्राणां महिषामृगाणां श्रेणोरुद्राणागं स्मृतिर्दर्वनागं सोमं पवित्रप्रत्येतरवर्षिन् ब्रह्मणाय नमः अक्षतां समर्पयामि हरिद्रासहितकुङ्कुमगन्धाक्षतपुष्पान् समर्पयामि तदादौ विदमानस्य होमद्रव्येण आज्यं विलाप्य महागणपतये नमः गणानान्तपा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्ते तथा स्वाहा गणानान्तपा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्ते तथा स्वाहा महागणपति तन्नोमा ओं गौरीर्मिमाया शरणानि दक्षते कपति द्विपदेशा चतुष्पदी अष्टापदी नवपदी बभूवसी सात्रा अक्षरा परमे व्यमन् स्वाहा गौरी तन्नोमा ओं गौरीर्मिमाया शरणानि दक्षते कपति द्विपदेशा चतुष्पदी अष्टापदी नवपदी बभूवसी सात्रा अक्षरा परमे व्यमन् स्वाहा गौरी तन्नोमा ओं गौरीर्मिमाया शरणानि दक्षते कपद्मा ओं आसत्येन रजसा वर्तमाननिवेशेन मृतन्मत्यञ्च हिरण्येन सवितार्थेन देवो यादि भुवनानि पश्यन् स्वाहा ओं अग्निन्दूतं वृणीमहे भूतारं विश्ववेदसम् अस्य यज्ञस्य सकृतज्ञ स्वाहा ओं अग्निर्मूर्धादिवः कृतिपृथिव्या अयम् अपागुं रेतागुंसन्वदे स्वाहा ओं आसत्येन रजसा वर्तमाननिवेशेन मृतन्मत्यञ्च हिरण्येन सवितार्थेन देवो यादि भुवनानि पश्यन् स्वाहा ओं अग्निं कद्रुद्राय प्रचेतसे मेडुष्टमाय दव्यसे ओजेमशन्तमगमृते स्वाहा ओं आप्याय स्वसमेतुते विश्वतः सोमवृष्णियो भवावाचस्य सङ्गते स्वाहा ओं अप्सु मे सोमो प्रतर्विश्वानि वेशजः अग्निञ्च विश्वशम्भुवावश्य विश्ववेशजे स्वाहा ओं गौरेणमिष्टापूर्ते सकं श्रेयधामयञ्च पुनः कन्वग्स्वापितरं यमानामन्वादागुं स्वेत्वे दन्तमेदग्स्वाहा ओमिदं विष्णुर्वचक्रमे त्रेधानि तदेवदं समाडवस्य पागुं सुरे स्वाहा ओं सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्रुता वर्तमाध्यवादिकृतवज्जनेषु यद्धेदेच वसर्त प्रजाता ततस्मात् द्रविणं देशत्रग स्वाहा बृहस्पति अति अद्रयोरः आद्यमध्यवादिकृतवज्जनेषु यद्धेदेच वसर्त प्रजाता ततस्मात् द्रविणं देशत्रग स्वाहा ब्रह्मजज्ञानं प्रथमं प्रस्तात् विषेमत सरजो वेण आवः सबुद्ध्या उपमानस्य विष्टा सदस्य निमसदस्य विवाहगमस्य केवल स्वाहा ओं शुक्रन्ते अन्यद्विषदन्ते अन्यद्विहिरूपे हरि ज्योतिभासि विश्वाय मायावशिष्वदाव भद्रादे पुषन्निहराद्रस्य स्वाहा ओं इन्द्राणि मासुराणि सुपत्नी महमश्रवं न हि यस्या परञ्जरसमरते पदे स्वाहा ओं इन्द्रमरुत्वा ह्यवाय शोभमिदास्यार्येति विवृषदश्च तवः प्रणीते तवसोर्शर्वनिववासकवयश्च ज्ञा स्वाहा ओं शमग्निरग्निभिस्करश्चन्नस्तवतु सूर्यः संवादो वातु परपावृषद स्वाहा ओं यमाय सोमगं सुनता यमाय जुहुताविः यमगं यज्ञो गच्छदग्निदो द्वारङ्कृत स्वाहा ओं प्रजापतित्वदेतान्यन्या पतयोरेणां स्वाहा ओं कयानि चित्रा भुवदूते सदा व्रतत्सका कया षष्ठया व्रतां स्वाहा ओं आयङ्गो वृष्णिरक्रमेत सनन्मातरं पुनः पितरं च प्रयन्सुव स्वाहा नमोस्तु सर्वेभ्यो ये केतपृथिवीमन ये अन्तरिक्षमे दिविदेभ्यः सर्वेभ्यो नमः स्वाहा ओं केतं कर्मण केतवेपेशो मर्यापेशजे समशश्वतरजान्तमस्मै चित्रक्षत्रं चित्रतां पयोधां चन्द्रं रयिं पुरवीरं बृहन्तं चन्द्रचन्द्रान् मृगते यवस्व स्वाहा ओं ब्रह्मादेवानां पदवीकवीनां शर्विप्राणां महिषो मृगाणां श्रेणो रुद्राणागं सदितिर्दर्वनागं सोमं पवित्रप्रत्येतरेभन् स्वाहा मंत्रोक्तदेवताय धन्नमः ओं इन्द्रं भविष्यतस्पर्यवामहे जनेभ्यः अस्माकमस्य केवल स्वाहा इन्द्राय नमः ओं अग्निन्दूतं वृणीमहे भूतारं विश्ववेदसम् अस्य यज्ञस्य सकृतज्ञ स्वाहा अग्नेय नमः ओं यमाय सोमगं सुनुता यमाय जुहुताविः यमगं यज्ञो गच्छदग्निदोदो अनङ्कृत स्वाहा ओं मूषणपरा परानिरतया प्रतिष्ठया सह स्वाहा ओं तत्त्वायामि ब्रह्मणा वन्दमानसदाशास्य जमानहिर्भिः अहेडमानो वर्णे हवोज्जनसमानाय प्रमोषे स्वाहा वर्णाय तन्नाम आराधन्यं विदुद्यगुं सवयं विदुश्रवणं यो ददात तस्मै स्वाहा ईशानां भार्याणां क्षयन्तीं शर्षरीणाम् अपोयाजादिवेशजं स्वाहा ईशान्ये रुद्राय तन्नमः ओं गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं
ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्ससादक स्वाहा गणपति तन्नाम ॐ जातवेदसे सुनवाम सोममरातीतो नितः दिवेदः सनः परिषद दुर्गाणि विश्वानावेव सन्तं निरतातिग्निः स्वाहा दुर्गाय तन्नाम ॐ क्षेत्रस्य पदिना वियुगं हितेनेव जयामसि कामश्वं पोषयित्वा धुनां मृडायति दृशे स्वाहा क्षेत्रपालकाय तन्नाम ॐ एत इन्द्र भयामहे तथा नामगमं जग्निदूतया विदृशो विमृतो जहि स्वाहा अभयंकराय नम ओं वास्तो अस्पदे प्रतिजाने स्मान् स्वाविशनमेव भवानः यत्वे महे प्रतिदन्नशन्नयेद्विपदे शं चतुष्पदे स्वाहा वास्तुपुरुषाय नम ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्भक्षे यमामृता स्वाहा मृत्युञ्जय नम ओं त्र्यम्बकमिजामहे सुगन्धिमामृता स्वाहा मृत्युंजय नम ओं अपमृत्युरपक्षितमपेतशपदं जिहि अथा नग्नावहराय स्पोषकं सहस्रणो एते सहस्रमैतं पाशा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् विजामहे मृत्यवे स्वाहा नमो रुद्राय विष्णवे मृत्युर्मे पाहि स्वाहा अपमृत्युंजय नम मृत्युंजयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय नमः स्वाहा मन्त्रोक्तदेवताय नमः विषेमदेवहितं यदायुः स्वस्ति न इन्द्रो बुद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि पायसमन्ता स्वाहा तं वाङ्मयस्त्वं चिन्मयः तमानन्दमयस्त्वं ब्रह्ममयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्त्वा जायते सर्वं जगदिदं तत्त्वसिष्ठते सर्वं जगदिदं द्वैलयमेशसे सर्वं जगदिदं द्वय प्रत्येते तं भूमिरापो नलो निलो नभः तं चत्वारि वा आत्मदानि स्वाहा तं गुणत्रयातीतः तं मूलाधारास्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं स्वाहा गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितौ तारेण ऋद्धौ एतत्तवमनुस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् भिन्दरुत्तररूपम् नादसन्धानां संविधा सन्धिः सैषा गणेशविद्या गणकर्षिः यजुर्गायत्रीछन्दः महागणपतिर्देवता ॐ गं गणपते नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा भक्तानुकम्पिनं देवं जगत्कारणमच्युतो आविर्भूतं च हृष्टादो प्रकृतेः पुरुषात् परम् एवं ध्यायेत् यो नित्यं स योगियोगिनां परस्वाहा नमो व्रातपतये नमो गणपतये नमः प्रथमपदे नमस्य स्थिरम्भोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरधमुष्वानावेव सिन्धुं दुरितातिग्निः स्वाहा तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचरीं खर्मफलेशुष्टां दुर्गां देवीकं शरणमहं प्रपद्ये सुतरसितरसे नमः स्वाहा अग्ने त्वं पारयानव्योऽस्मान् स्वस्तिभिर्दुर्गाणि विश्वा पोष्यपृथिवी बहुलान वर्वे भव तोकायतनयाय शम्यो स्वाहा विश्वानि नो दुर्गः जातवेदस्सिन्धन्ननावादुरितात्म्यवर्षे अग्ने त्रिवन्मनसा गृणानो अस्माकं बोध्यवितातनूनां स्वाहा पृतनाचितकं सहमानमुग्रमगान् विश्वाक्षामध्येव अतिदुरितातिग्निः स्वाहा ॐ प्रज्ञोषकमीड्योद्वरे सनातभूतानव्यस्सत्से स्वाञ्चाग्नेतनमं पिप्रेस्मा स्वभ्यं च सौभगमायुजस्वा रणुसञ्चरेम स्वाहा नागस्य वृक्षमपि संवसानो वैष्णवीं लोकैहमादयन्तां स्वाहा कात्यायनाय विद्महे कन्याकुमारधीमहि अश्वपूर्वामृतमध्यामस्तिनाथप्रबोधिनीं श्रियं देवी उपक्वये श्रीर्वा देवेशदां स्वाहा कांसो अस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सदा पद्मवर्णान्तामिहोपक्वये श्रियं स्वाहा चन्द्रां प्रभासक्षोदबिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च भाक्ष्या लक्ष्मीं स्वाहा उपैतु मां देवसख कीर्तिशमणिना सह प्रादुर्भूतोऽस्फुरां श्रेष्ठीं कीर्तिमृद्धिं ददातु मे स्वाहा क्षुतिवासामलां ज्येष्ठलक्ष्मीर्नाशयाम्यः अभूतिमसमृद्धिं च सर्वार्निर्नृत मे गृहा स्वाहा गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीशिनी ईश्वरीकं सर्वभूतानां ताविहोपक्वये श्रियं स्वाहा मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यस्य महीर्श्रीर्षयतांश स्वाहा कर्धमेन प्रजाभूता महि सम्भव कर्तवान् श्रियं वासे मे कुले मातरपद्माननीं स्वाहा आपर्षन्तो युक्तानि क्लेतवसमे गृहे यशोदेवे मातरं श्रियं वासे आर्द्रामिः करणे वष्टिं पिङ्गलां पद्माननीं चन्द्रामिरण्मयीं लक्ष्मीं
जातवेदो ममाव स्वाहा यक्षुचिप्रेतो भूत्वा जयादजमन्महं श्रियः पञ्चदशच्चञ्च श्रीकाम सततञ्जपे स्वाहा आनन्दकर्तमेच्छेवाचिक्लेति विश्रुतः रथेश्चेत्रया पुत्रा स्वयं श्रीरेव विश्वाया विगोरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मां स्वाहा चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमैश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मी उपास्महे स्वाहा धनमग्निर्धन वैनदेयं सोमं पिबसोमिं पिबदवृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी स्वाहा न क्रोधो न समात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसोक्तञ्जपे सदा स्वाहा वर्षन्तु ते विभावरिदिवोऽभ्यस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विशोचहि स्वाहा पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षेः विश्वप्रिये विष्णुमनोनुकूले पद्मपुत्रायताक्षी गम्भीरावर्तनाभिस्तनवरणिता शुभ्रवस्तोत्तरय्या स्वाहा लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिकनकजतै स्नापिता हेमकुम्भै नित्यं सा पद्मासनस्था मम वसतु गृहे सर्वमाङ्गल्ययुक्तां स्वाहा लक्ष्मीं क्षीरसमुद्राजतब्धा विभव ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसजां वन्दे मुकुन्दप्रियां स्वाहा शुद्धलक्ष्मीर्मोक्षलक्ष्मीं जयलक्ष्मीं सरस्वतीं श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते स्वाहा सक्तुमि विदितवनावनचित्रधीरा मनसा वाचमकृता अत्रासका सख्यानिजान्तिभद्रैषा लक्ष्मीर्निहितादिवाचे स्वाहा ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं क्लीं महालक्ष्मी नमः स्वाहा ॐ श्रीं ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं क्लीं महालक्ष्मी नमः स्वाहा ॐ श्रीं ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं क्लीं महालक्ष्मी नमः स्वाहा ॐ श्रीं ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं क्लीं महालक्ष्मी नमः स्वाहा ॐ श्रीं ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं क्लीं महालक्ष्मी नमः स्वाहा ॐ श्रीं ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं क्लीं महालक्ष्मी नमः स्वाहा ॐ श्रीं ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं क्लीं महालक्ष्मी नमः स्वाहा मंत्रोक्तदेवताय नमः ॐ प्रणो देवी सरस्वती वाजेभिर्वाजनीवते धीनामवित्र्यवतो स्वाहा सरस्वत्यै नमः वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा मंत्रोक्तदेवतायै नमः अजितेन मग्गुस्ता अनुमतेन मग्गुस्ता सरस्वतेन मग्गुस्ता देवसवितप्रासावि आचरच संकल्पितावाहित मंडपदवेद होमेन सर्वात्म सर्वं श्रीघ्नेश्वर स्वामी देवता सुप्रीत सुप्रसन्ना वरदाव यजमान संकल्पित कर्म विद्या समस्तायां दिनदिनाभिवृद्ध्यर्थं नरदृष्टि दृष्टिदोष निवारणार्थं मन्यसूक्त हवनाख्यमहं करिष्ये ओम यस्ते मन्या विदद्वज्रसायकतः वोज पुष्यति विश्वमानुषगो साख्या मदा समार्यन्त्वया आयुजा सहस्प्रतिरसा स्वदा स्वाहा मन्युरिन्द्रो मन्युरेवासदेव मन्युर्होता वर्णो जातवेदाः मन्यं विशैलते मान अभिहि मन्यो तपसस्तमेयान् सपसा युजा विजयशत्रो न अमित्रः वृत्रः दस्यः च विश्वावसून्या
भरात्पन्ना स्वाहा त्वं हिमन्यो अभिभूत्योजा स्वयंभूर्भावो अभिमातिशाहः विश्वजर्षिणः सहुरिस्सः वारस्मा सुज पृतनासुदेः स्वाहा भागस्सन्नमपरे तस्मितवक्रतुमाता विसस्य प्रचेतः तन्त्वा मन्यो कृतुर्जिः लाहं स्वातुर्भरदेया स्वाहा अयन्ते अस्मे ह्रवां प्रति जनः सहुरे विश्वदायः मन्यो वज्रणभिमामावावत्सहना अजस्य मृतभो अद्यापे स्वाहा अभिप्रेहि दक्षिणतो भवामेदा वृत्राणि जङ्घना बभूरे जुहोमि ते धरणमद्वग्रौ भा उपांशु प्रथमा विभावा स्वाहा त्वया मन्यो सरदमार्जुन्तर्षमानासो दुषिता मृत्वः तिग्मेशवायिदा संशशा विप्रयन्तु नरो अग्निरूपा स्वाहा अग्निरिव मन्यो दुषितः सहस्वसेनानीर्न सहुरे हुतये हत्वा यशत्रून् विभजस्य वेदवोजो विमान विमृतो नदस्य स्वाहा सहस्वमन्याभिमातिमस्मै रुजन् मृणन् प्रमृणन् प्रेषत्रून् उग्रन्ते पाजो ननवारु रुद्रे वशीवशन्नयसे एकजत्वं स्वाहा एको बहूनाम संयमीलितो विषं युदये संशशादि अकृत्वर्क्वया युजा वयं जुमन्तं कोशो विजयाय कृणमहे स्वाहा विजेशकुतीन्द्र इवानवभ्रवो स्वाहा संसृष्टं धनामुभयो समाकृतमस्मभ्यं दत्ताम्बरुणश्च मन्युः बिजं ददानाहृते शत्रवपराजितासो अपनिलयन्तां स्वाहा धनवानागा धनवनाजिञ्चेम धनवना तीव्र समदो जयेम धनुशत्रोरवकामं कृणोति धनवना सर्वा प्रतिशो जयेम स्वाहा मञ्जुराजाय विद्महे तापसपुत्राय धीमहि तन्नो मञ्जु प्रचोदयात् स्वाहा आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा वज्रणकाय विद्महे दीक्षदग्गुष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा मंत्रोक्तदेवताय नमः तत्पुरुषाय स्वाहा वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् स्वाहा हंसांसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा मंत्रोक्तदेवताय नमः अदितेन मग्गस्ताः अनुमतेन मग्गस्ताः सरस्वतेन मग्गस्ताः देवसवितप्रासावि आचरितावाहितमण्डपदेवता होमेन सर्वात्मक सर्वं श्री विघ्नेश्वर स्वामिदेवता सुप्रीता सुप्रसन्न वरदा तदादो मंत्रतंत्र क्रियावस्तुलोपाप्तं प्रायश्चितमनाख्यमहं करिष्येत् भू स्वाहा अग्निजन्नोम भुव स्वाहा वायुजन्नोम स्व स्वाहा सूर्यायजन्नोम भूर्भुवस्व स्वाहा प्रजापतयजन्नोम नमस्कारान् करोमि तदादो पूर्णाहुतिर्विदत्तमां जुहोति सर्वं वै पूर्णाहुतिः पूर्णाहुति द्रव्य देवताभ्यर्म गन्धाक्षतपुष्पाणि रभ्यच्च सुमङ्गलेर्यं मधुर्यमागुं समेत पश्यतां सौभाग्यमस्मै दत्त्वा जातास्तं विपरेतनाया गुङ्गूर्यासनिवालया राकाया सरस्वतीम् इन्द्राणीं मह्पुतिवर्णानीं स्वस्तये पूर्णाहुतिरधिष्ठानदेवताभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि नमस्कारान् करोमि तदादौ सङ्कल्पितकर्मणे द्वादशमारमाज्यं शुचं पूरयित्वा एकं द्वे त्रीणि चत्वारि अष्टौ नव दश एकादश द्वादशमारमाज्यं शुचं पूरयित्वा नमस्कारान् करोमि विघ्नेश्वराय नमः वै विष्णुः यज्ञ एवान् तदप्रतिष्ठीं वैरोजनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अत इदं विष्णवे शरण्यर्भवति यज्ञो वै विष्णुः यज्ञ एवान् तदप्रतिष्ठते श्रोत्रजुहोति विष्णवे स्वाहा यज्ञायै स्वाहा प्रतिष्ठायै स्वाहेति पूर्णाहुतिर्व्युत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति सर्वं जयति अतवसोद्धारः च मे न कामच्च मे कामच्च मे सौमनसच्च मे भद्रञ्च मे श्रेयच्च मे वस्यच्च भसच्च मे भगच्च मे द्रविणञ्च मे अन्ताच मे धर्ताच मे क्षेमच्च मे धृतिच्च मे विश्वञ्च मे महच्च मे संविच मे ज्ञात्रञ्च मे सूर्च मे असोच्च मे क्षीरञ्च मे लयच्च मे वृतञ्च मे वृतञ्च विक्ष्मञ्च मे नामयच्च मे च मे शेनञ्च मे सूषा च मे सुदिनञ्च मे नमः स्वाहा विघ्नेश्वर भगवान् की जय तदादो नारिकेलफलोदकं विदाय सौम्या धरणीर्या फलापुष्पेया पुष्पिणी बृहस्पति प्रदोदास्तान मुञ्चन्द्वगम्
या फलनीर्या बलापुष्पाया च पुष्पिनी बृहस्पति प्रचोदात् सानो मुञ्चन्वगमसः यज्ञेश्वराय नमः नमस्कारान् करोमि वायुव्यकोनि अश्वत्थ प्रमाणे गन्धाक्षतपुष्पाणि रभ्यश्च ఇక్కడ పసుపు కుంకుమ వేయండి మేడం అక్షతలు वायुव्यकोनि अश्वत्थ प्रमाणे गन्धाक्षतपुष्पाणि समर्पयामि अतः श्रीविघ्नेश्वराय नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्कारान् करोमि तथादौ नैवेद्य अपानाय स्वाहा व्यानाय स्वाहा समानाय सुधानाय पूर्णब्रह्मणे नमः नैवेद्यं गृहीत्वा त्रय नमस्कार प्रदक्षिणान् करोमि सरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भवां शरणागतवत्सला अन्यदा शरणं नास्ति त्वमेव शरणं मम रक्ष रक्षोपतासन रक्ष रक्ष यज्ञेश्वर यज्ञेशाच्युत गोविन्द माधव अनंत केशव कृष्ण विष्णु वृषीकेश वासुदेव नमोऽस्तुराय नमः सर्वापचारार्थे त्रय नमस्कार प्रदक्षिणार्थे वायुव्यकोणे अक्षतां समर्पयामि नमस्कारान् करोमि वायुव्यानिके अक्षतं అక్కడ బయట బయట కాస్తంత ఆజ్యపాత్ర నుంచి ఒక చుక్క నెయ్యి తీసుకొని రెండు చేతులు రాసుకొని దోషాలు పట్టుకొని యశః ప్రజ్ఞాం విద్యాం బుద్ధిం శ్రియం తేజః ఆయుష్యం ఆరోగ్యం ఐశ్వర్యం కీర్తిం దేహి మే యజ్ఞేశ్వర మమ ఆరోగ్యం ఐశ్వర్యం కీర్తిం దేహి మే యజ్ఞేశ్వర ఓం నమ ఇది నమస్కారం తీసుకొని ఒకసారి అగ్నిదేవుడికి ఇలా చేతులు చూపించేసి ఆ నెయ్యిని చేతులకి కాడికి भद्रायै नमः ओम महामायै नमः ओम वरप्रदायै नमः ओम श्रीप्रदायै नमः ओम पद्मनिलायै नमः ओम पद्माक्षे नमः ओम पद्मवक्त्रायै नमः ओम रमायै नमः ओम परायै नमः ओम कामरूपायै नमः ओम महाविद्यायै नमः ओम महापातकनाशिन्ये नमः ओम महाश्रयायै नमः ओम मालिन्ये नमः ओम महाभोगायै नमः ओम दिव्यांगायै नमः ओम सुरवन्दितायै नमः ओम महाकाल्ये नमः ओम महापाशायै नमः ओम महाकरायै नमः ओम महांकुशायै नमः ओम पीतायै नमः ओम विमलायै नमः ओम विश्वायै नमः ओम विद्युन्मालायै नमः ओम वैष्णव्ये नमः ओम चंद्रिकायै नमः ओम चंद्रवदनायै नमः ओम चंद्रलेख विभूषितायै नमः ओम सावित्रे नमः ओम सुरसायै नमः ओम देव्ये नमः ओम दिव्यालंकारभूषितायै नमः ओम वाग्देव्ये नमः ओम वसुधायै नमः ओम तीव्रायै नमः ओम महाभद्रायै नमः ओम महाबलाय नमः ओम भोगदायै नमः ओम भारत्ये नमः ओम भामायै नमः ओम गोविन्दायै नमः ओम गोमत्ये नमः ओम शिवायै नमः ओम जटिलायै नमः ओम विंध्यवासायै नमः ओम विंध्याचल विराजितायै नमः ओम चंडिकायै नमः ओम वैष्णव्ये नमः ओम ब्राह्म्ये नमः ओम ब्रह्मज्ञानसकाधानये नमः ओम सौदविन्याय नमः ओम सुधामूर्ते नमः ओम सुभद्राय नमः ओम सुरपूजिताय नमः ओम सुभासिन्ये नमः ओम सुनाशायै नमः ओम विनिद्रायै नमः पद्मलोचनाय नमः ओम विद्यारूपाय नमः ओम विशालाक्षे नमः ब्रह्मजायै नमः महाफलाय नमः ओम त्रैमूर्ते सोमभासुर प्रमथिन्ये नमः ओम सुभदाय नमः ओम सदात्विकाय नमः रक्तबीज निहंत्रये नमः ओम चामुण्डाय नमः ओम चाण्डिकाय नमः अंबिकाय नमः ओम मुण्डकाय प्रहारिण्ये नमः धूमलोचमर्दनाय नमः सर्वदेवस्तुताय नमः सौम्याय नमः सुरासुर नमस्कृत्ये नमः ओम वाग्देव्ये नमः वारा रोहाय नमः वराह्ये नमः वराजिसन्ये नमः चित्रांबराय नमः चित्रगंधाय नमः ओम चित्रमाल्या विभूषिताय नमः ओम कांत्याय नमः ओम कामदाय नमः वन्द्याय नमः विद्यासुरपूजिताय नमः ओम श्वेतानायनाय नमः ओम नीलाभुजाय नमः ओम चतुर्वर्ग फलप्रदाय नमः ओम चतुरान साम्राज्याय नमः रक्तमध्याय नमः ओम निरंजनाय नमः हंसाय नमः ओम नीलजंघाय नमः ओम ब्रह्मा विष्णु शिवात्मा परिमल कुंकुमार्चनं समर्पयामि नमस्कारान् करोमि तदादौ सरस्वत्यै नमः धूपमाग्रापयामि अंगं गुग्गुलोपेतं सुगन्धं च मनोहरं विलेपनं सुरश्रेष्ठां प्रीत्यर्थं हृदिकृष्यतां महाधरस्वत्यै नमः धूपमाग्रापयामि बुद्धिः जातवेदोपघ्नं निरृतं मम पशोगस्य मक्ष्यमा अनया श्री नैवेद्यार्थे महानैवेद्यपूर्वक फलनैवेद्य निवेदयामि ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य प्रतन्त्वा
वाक्येन परिषिञ्चामि अमृतमसमृतोत्तरणमसि नैवेद्यधानस्वपूर्णब्रह्मणे नमः नैवेद्यं समर्पयमस्तो प्रक्षालयामि पादो प्रक्षालयामि मुखे शुद्धाजलं समर्पयामि नैवेद्यं समर्पयामि नैवेद्यशर्वणानन्तरं ताम्बूलार्थे अक्षतां लक्ष्मी श्री सरस्वती प्रेम मीरगै कुनुमारा महारती श्री काली श्री लक्ष्मी श्री सरस्वती प्रेम मीरगै कुनुमारा महारती ज्ञानुलैन गानी विज्ञानुलैन गानी अनुवंशिक श्रुत शिवा धानुलैन गानी ज्ञानुलैन गानी विज्ञानुलैन गानी अनिवंशिक व्रत सुविधानुलैन गानी नी माया मोहितुलై నిలిచియుందురు మేమే అనుభావమందు చిక్కుకొందురు నీ మాయా మోహితులై నిలిచియుందురు మేమే అనుభావమందు చిక్కుకొందురు శ్రీ కాళి శ్రీ లక్ష్మి శ్రీ సరస్వతి ప్రేమ మీరగై కొనుమారా మహారతి దుర్గయని తలచి నీ తోడు కొరకు విలచి దుర్గమ సంసార విపున వీధులందు నిలచి దుర్గయని తలచి సగుచుందురు కల్లగదు శుభములనే అందుకొందురు ఎల్ల జనుల బీపి తొలగి ఎసగుచుందురు కల్లగదు శుభములనే అందుకొందురు శ్రీ కాళి శ్రీ లక్ష్మి శ్రీ సరస్వతి ప్రేమ మీరగై కొనుమారా మహారతి శ్రీ కాళి శ్రీ లక్ష్మి శ్రీ సరస్వతి ప్రేమ మీరగై కొనుమారా మహారతి ప్రేమ మీరగై కొనుమారా మహారతి सम्राट् विराजनोग्रहे लक्ष्मीराष्ट्रश्रियां केतयामाधकुंभजामधे मानो हि कुन्ध्रे जातवेदो कामस्त्वं पुरुषं जगतुः अभिप्रदकृतागये श्रियामः परिपादया प्रणादेवी सरस्वती वाजेभिर्वाजिनीवते धीनामवित्र्यवतु मङ्गलं सुमुखो देवा मङ्गलं चाकुवाहन मङ्गलं विघ्नराजाय मङ्गलं स्कन्दपूर्वजा न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्वद्वाणि वर्धन्ते तद्धाम परमं मम अनया श्री महासरस्वत्यै नमः आनन्द सुन्दर दिव्य मंगल नीराजनं समर्पयामि नियम समर्पयामि रक्षाधारयामि नमस्कारान् करोमि सञ्जय श्रीरस्तु समस्त मंगलानि भवन्तु नित्यो महासरस्वत्यै नमः आनन्द सुन्दर दिव्य मंगल नीराजन दीपं दर्शयामि नमस्कारान् करोमि ओम जातवेदसे सनवावसो ममरातेतो निदः दिवेदः सन परिषद दुर्गाणि विश्वानावेव सन्दन्धन करोमि यो वेदादौ स्वर प्रोक्तो वेदान्तरमेश्वर जगदीश्वर वेदोक्त सुवर्ण दिव्य मंत्र पुष्पांजलिं समर्पयामि महासरस्वत्यै नमः पादारविन्दयोः अक्षतां समर्पयामि नमः अन्तररूपाणि च तानि प्रणश्यन्तीं प्रदक्षिणं पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभवान्त्रायमान् कृपया देव शरणागतवत्सल अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो परमेश्वरि जगदीश्वर आत्मपूर्वक त्रय नमस्कार प्रत्यादरवकृतव पूजा क्रियादिषु जीवनं संपूर्णतां यातिं श्रद्धे वन्दे तमच्युतं च प्रणिस मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरि जगदीश्वरि यत्पूजितं मया देव परिपूर्णं तदस्तु मे मम संकल्पित कर्मणि अस्मिन् श्री पंचमी शुभ दिवसे सरस्वती देवता आचरित ध्यान आवाहन षोडश उपचारिक अर्चना अभिषेकन होमेन पूजनेन सर्वात्मक सर्वं श्री महासरस्वती देवता दिव्य चरणार विन्दार्पणम् अस्तु अपराधं सहस्राणि क्रियन्ते अहर्निशं मया दासोऽयं माम् इति मां मत्वा क्षमत्वा परमेश्वरी बोल जगदम्ब विश्वपालिनी माता की सरस्वती माता की काल मृत्युहरणं सर्वव्याधि निवारणं समस्त पापक्षयकरणं सरस्वती देवता कालोकं पावनं
बृहस्पति प्रसूदा सानो मुञ्चन्त्वग्मसः श्री महासरस्वती देवता परिपूर्ण कृपा कटाक्ष वीक्षण फलसिद्धिरस्तु तथास्तु। మాత్రే నమః. ఈరోజు మన జన్నాపల్లి గ్రామం నందున ఎస్ఎస్ఆర్ విద్యా సంస్థలు సిబిఎస్ఈ వారు మారయ్య గౌడ్ సార్, హరిత మేడం ఎండి గార్ల ఆధ్వర్యంలో ఇక్కడ స్కూలు ప్రారంభమైనప్పటి నుంచి కూడా ప్రతి సంవత్సరం కూడా సరస్వతి అమ్మవారి దేవాలయాన్ని కూడా నిర్మించడం జరిగింది. పిల్లల యొక్క విద్యా బుద్ధి చదువులు ఎల్లవేళల వారు మంచి చదువులతోని శుభం జరగాలన్న సంకల్పంతో అమ్మవారి యొక్క విగ్రహ ప్రతిష్టాపన కార్యక్రమం నిర్వహించుకొని ఈ సంవత్సరానికి 8 సంవత్సరాలు పూర్తి చేసుకుంటూ వార్షికోత్సవంగా శ్రీ పంచమి సందర్భంగా ప్రతి సంవత్సరం లాగానే ఈ సంవత్సరం కూడా అమ్మవారికి విశేషమైన పూజాది కార్యక్రమాలు, హోమాలు, అలాగే కుంకుమార్చన కార్యక్రమం, అమ్మవారికి అభిషేకం అలంకరణ కార్యక్రమం నిర్వహించడం జరిగింది. ఇక్కడ ఉండే విద్యార్థులకు, వారి యొక్క పిల్లలకు, తల్లిదండ్రులందరూ కూడా ఆ అమ్మవారి యొక్క అనుగ్రహంతో పిల్లలకు మంచి చదువు విద్యాబుద్ధులతోని మరింతగా ఎదుగుదల కావాలని చెప్పేసి అమ్మవారిని ప్రార్థన చేస్తూ విశేషంగా అమ్మవారికి పూజా కార్యక్రమాలు మన మారయ్య గౌడ్ సార్ అలాగే హరిత మేడం వారి యొక్క ఆధ్వర్యంలో వివిధ పూజా కార్యక్రమాలు ఉదయం వేళ నుంచి ఈ సమయం మధ్యాహ్నం వరకు కూడా నిర్వహించడం జరిగింది. కావున ఈరోజు వసంత పంచమి సందర్భంగా ఆ సరస్వతి అమ్మవారి యొక్క కృపా కటాక్షాలు పిల్లలందరిపైన ఉండి మంచి చదువు విద్యాబుద్ధులతోని ఎదుగుదల కావాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ శ్రీమాత్రే నమః. అన్నం పెట్టుకోరమ్మా. తీసుకో మొక్కిన Open your eyes and pray, not closing. हमारे कहीं की पंप देती है हम 6 फीट पंखो हमसे छोड़ देते 3 इंच
ఇంకే షుగర్ అవన్నీ తీసుకోండి. తాళం నాకైతే కనిపిస్తలేదు మీ దగ్గర. ఇక్కడనే ఉంటుంది చూడు. అయినా ఉండని. నువ్వు గంట తీసుకుని వదిలే ఒక్కదాన్ని అయితే మనకు. సాగర్ బాయ్ పోతున్నాడా? సాగర్ బాయ్ నన్ను తీసుకొస్తా.